oh <laughs> கன்யக காம்பம்மா மகதாயே நம்மன்னு பாடம்மா மகதாயே நம்மன்னு காப்பாடம்மா வாசவி நம்ம கன்ய காம்பம்மா வாசவி நம்ம அம்மா

अथ पञ्चामृतस्नानमन्त्राः अथ क्षीरस्नानम् ओम् आप्याजस्वसमेतु ते विश्वतः सोमवृष्णिजम् भवाजस्य सङ्गते क्षीरस्नानम् समर्पयामि शुद्धोदकेन स्नपजिष्ये ॐ जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भव स्वमा भवोद्भवाय नमः सिद्धोदकस्नानम् समर्पयामि अथ दधिस्नानम् ओम् दधिक्राम्णो अकारिषन् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुम् शितारिशत् दधि स्नानम् समर्पयामि अथ शुद्धोदकस्नानम् जनमो ज्येष्ठा ज्येष्ठामः श्रेष्ठा जनमो रुद्रा रुद्राकरणा जनमो बलविकरणा जनमो बला जनमो बलप्रमथना जनमः सर्वभूतदमना जनमो मनोन्मना जनमः शुद्धोदकस्नानम् समर्पयामि अथ आद्य स्नानम् ॐ शुक्रमसि ज्योतिरसिते जोसि देवो वः त्वच्छिद्रेण पवित्रेण वसोऽसूर्यस्य रश्मिभिः आद्यस्नानम् समर्पयामि अथ शुद्धोदकस्नानम् अघोरेभ्योऽघोरेभ्य घोरघोरतरेभ्यः